ओम ह्रीं नमः ओम ह्रीं चतुर्भुजाय नमः ओम ह्रीं चतुर्भुजाय नमः ओम ह्रीं चतुर्सनाय नमः ओम ह्रीं अनादेवं मन्त्रे कुमाशं शान्तं तुष्टिं तुष्टिं च गुरु गुरु स्वाहा। ओम नमो अर्हते भगवते प्रक्षिया शेष दोषकं च दिव्य तेजो मूर्ते नमः श्री शांतनाथ शांतराय सर्व विघ्न विनाशनाय सर्व पाप विनाशनाय सर्व परिकृत शत्रु पत्र विनाशनाय सर्व क्षाम राम विनाशनाय ओम धाम ह्रीं ह्रूं ह्रौं दास्य अश्यावसनम सब शांति तुष्टिं तुष्टिं च गुरु गुरु स्वाहा। ओम गुरुं क्षुं फट् किरीटं किरीटं गादय गादय परब्रह्माणि स्फुट स्फुट सिद्धविज्ञान गुरु गुरु परमंत्रां छिन्न छिन्न परमंत्राणि भिन्न भिन्न शां शां वा वा हुं फट् सर्वशान्तिर्भवतु स्वाहा। ओम ह्रीं धर्म शिक्षा श्रीमान सूर्य सेन कुमारा महेंद्र कुमारा संजय कुमारा आदि समस्त परिवारस्य श्रीमान उमेश कुमार अम्बा निवास श्रीमान दिनेश कुमारस्य श्रीमान विजय कुमार अम्बा गौरव कुमार बॉम्बे अम्बा आदि समस्त श्रावक श्रावकगणस्य समस्त सिंहोनिया जैन समाजस्य मम पंडित राजेंद्र कुमार आदि समस्त भारत देशस्य समस्त विश्वस्य समस्त भारत हिंदुस्तान पाकिस्तान बांग्लादेश चाइना यूक्रेन रूस बलूचिस्तान समस्त विश्वस्य अमेरिका आदि समस्त विश्वस्य सर्वोपद्रव शांति गुरु गुरु नमः। ओम ह्रीं नमः शिशुं राजेंद्र कुमार सौरभ कुमार प्रथम कुमार ब्रजेश कुमार आशीष कुमार सोनू पिंटू नीलेश बिट्टू आदि संजय आदि समस्त श्रावक श्रावकगणस्य एवं सिमोनिया जैन समाजस्य सर्वोपद्रव शांति गुरु गुरु नमः। तम भक्ति प्रसाद लक्ष्मी सिंहोनिया पुरराज पदभ्रष्टोपद्रव दारिद्र्य भोपद्रव चक्र चक्र भोपद्रव प्रचंड पवनाम जीव भोपद्रव शाकिनी डाकिनी भूत पिशाच कृतोपद्रव दुर्भिक्ष व्यापार बुद्धि रहितोपद्रवणां विनाशनं भवतु। श्री शांतिरस्तु शिवमस्तु जयमस्तु नित्यमारोग्यमस्तु सर्वेषां तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु। समस्त उपस्थित श्रावक श्रावकगणस्य कुलगोत्रे चाभिवर्धितं स्वस्ति रुद्रं चास्तु झुंझिमं शय स्वाहा। ओम ह्रीं श्री विश्वादेवी जल ओम ह्रीं श्री विश्वादेवी दिव्य नमः सर्व शांति तुष्टिं पुष्टिं च गुरु गुरु स्वाहा। ओम अरण्यकमलवासिनी पापाकुचैंगर ज्वाला सरस्वती मम पापं हनुमन् दे छां छुं छुं छौं छा क्षीरवर्धविले अमृतसमय ओम नमो ओम स्वाहा। तव भक्ति प्रसाद ओम नमो भगवद्वड्डमान सहस्रहस्त चक्रं जलन्तं गच्छे आयासं पायालं लोयानं जुवेवा विवादे वरणांगणे वा तंगणे वा मोणे वा सजीव सत्तानं अपराजितो मधुमे लक्ष्य स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं हरं शिव अनाथ लघुरुत्तम नमः शांति तुष्टिं पुष्टिं च गुरु गुरु स्वाहा। ओम ह्रीं श्री शांतिनाथ जगत शांतिकर सर्वत्र शांति गुरु गुरु नमः। ओम ह्रीं श्री शांति गुरुत्वर्जनेन्द्र नमः सर्व शांति तुष्टिं पुष्टिं च गुरु गुरु स्वाहा। ओम ह्रीं श्री शांतिनाथ जनेन्द्र अष्टप्राध्याय मंडल श्री शांतिनाथ नमः सर्व शांति तुष्टिं पुष्टिं च गुरु गुरु स्वाहा। ओम ह्रीं परमो शंकर कल्याण मंगल लोक कल्याणं भवतु। शंभोजकानां प्रतिपालकानां महेन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरुषस्य राज्य करोतु शान्तिं भगवान् जनेन्द्र करोतु शान्तिं भगवान् जनेन्द्र करोतु शान्तिं भगवान् जनेन्द्र। आ जाओ।